वयम् ईश्वरं प्राप्तुं शक्नुमः यदि तम् आत्मनि वा अन्येषु जीवेषु न पश्यामः भवन्तः स्वविकासं स्वयमेव कुर्युः कोपि भवन्तं शिक्षयितुं वा आध्यात्मिकं कर्तुं वा न शक्नोति भवत् कृते अन्यः कोऽपि शिक्षकः नास्ति अपितु तु भवन्तः स्वयमेव स्युः भवन्तः ईश्वरे तावत्पर्यन्तं विश्वासं कर्तुं न शक्नुवन्ति यावत्पर्यन्तं भवताम् आत्मनि विश्वासः नास्ति उत्तिष्ठत जाग्रत वरान् निबोधत अस्माकं व्यक्तित्वं अस्माकं विचारे निहितं वर्तते अतः अवधानं भवेत् यत् भवन्तः किं विचारयन्ति इति यतः आन्तं तस्य परिणामः भवति उत्तमचरित्रस्य निर्माणं सहस्रधा पादाघातैः भवति यया अस्माकं जीवनस्य मानवतायाः चारित्र्यस्य च चा निर्माणं भवति यया च विचाराणां समन्वयं कर्तुं शक्नुयाम सा एव वास्तविकी शिक्षा अस्ति सुन्दरे शरीरे कुत्सितं मनः स्वर्णस्थाल्याम् अयसः कीलकमिव भवति ज्ञानं स्वयमेव वर्तमानमस्ति मनुष्यः केवलं तस्य आविष्कारं करोति दुर्बलतायै कदापि आश्रयं मादेहि भयं तान् जनान् कदापि न त्यजति ये अन्याय्येन अर्जयन्ति अथवा परेषां हानिं कुर्वन्ति सत्यं सहस्ररीत्या वक्तुं शक्यते तथापि प्रत्येकं सत्यमेव भविष्यति स एव अमरो वर्तते यो हि संसारादाकर्षितः नास्ति अस्माकं सर्वेषु कार्येषु त्रुटयः दोषाश्च अस्माकं शिक्षकाः सन्ति ये दोषान् आचरन्ति ते एव सत्यस्य मार्गं प्राप्नुवन्ति त्वमात्मानं विना अन्यस्य कस्यापि समक्षं नतमस्तको मा भव यावत् त्वं स्वम् महात्मारम् न मन्यसे तावत्तुम् मुक्तो भवितुम् नारहसि